अथ 27 सर्गः। तांस्तु ते सम्प्रवक्ष्यामि प्रेक्षमाणस्य यूथपान् राघवार्थे पराक्रान्ता येन रक्षन्ति जीवितम्। स्निग्धा यस्य बहुव्यामा दीर्घलाङ्गूलमाश्रिताः ताम्राः पीताः सिताः श्वेताः प्रकीर्णा घोरकर्मणः प्रगृहीताः प्रकाशन्ते सूर्यस्येव मरीचयः। पृथिव्याम् चानुकृष्यन्ते हरो नामैषवानरः यम् पृष्ठतोऽनुगच्छन्ति शतशोथसहस्रशः। वृक्षानुद्यम्य सहसालङ्कारोहणतत्पराः यूथपा हरिराजस्य किङ्कराः समुपस्थिताः। नीलानिव महामेघांस्तिष्ठतो यांस्तु पश्यसि असिताञ्जनसङ्काशान् युद्धे सत्यपराक्रमान् असङ्ख्येयान् निर्देशान् परम्पारमिवोदधेः। पर्वतेषु च ये केचिद्विषयेषु नदीषु च एते त्वामभिवर्तन्ते राजन् वृक्षाः सुदारुणाः। येषाम् मध्ये स्थितो राजन् भीमाक्षो भीमदर्शनः पर्जन्य इव जीमूतैः समन्तात् परिवारितः। वृक्षवन्तम् गिरिश्रेष्ठमध्यास्ते नर्मदाम् पिबन् सर्ववृक्षाणामधिपतिर्धूम्रो नामैष यूथपः। यवीयानस्य तु भ्राता पश्यैनम् पर्वतोपमम् भ्रात्रा समानो रूपेण विशिष्टस्तु पराक्रमे। स एष जाम्बवान्नाम महायूथपयूथपः प्रशान्तो गुरुवर्ती च सम्प्रहारेष्वमर्षणः। एतेन साह्यम् तु महत्कृतम् शक्रस्य धीमता दैवासुरे जाम्बवता लब्धाश्च बहवो वराः। आरुह्य पर्वताग्रेभ्यो महाभ्रविपुलाः शिलाः मुञ्चन्ति विपुलाकारा न मृत्योरुद्विजन्ति च। राक्षसानाम् च सदृशाः पिशाचानाम् च रोमशाः एतस्य सैन्या बहवो विचरन्त्यमितौजसः। य एनमभिसंरब्धम् प्लवमानमवस्थितम् प्रेक्षन्ते वानराः सर्वे स्थिता यूथपयूथपम्। एष राजन् सहस्राक्षम् पर्युपास्ते हरीश्वरः बलेन बलसंयुक्तो दम्भो नामैष यूथपः। यस्थितम् योजने शैलम् गच्छन् पार्श्वेन सेवते ऊर्ध्वम् तथैव कायेन गतः प्राप्नोति योजनम्। यस्मात्त्वपरमम् रूपम् चतुष्पात्सु न विद्यते श्रुतः सन्नादनो नाम वानराणाम् पितामहः। येन युद्धम् तदा दत्तम् रणे शक्रस्य धीमता पराजयश्च न प्राप्तः सोऽयम् यूथपयूथपः। यस्य विक्रममाणस्य शक्रस्येव पराक्रमः एष गन्धर्वकन्यायामुत्पन्नः कृष्णवर्त्मना। तदा देवासुरे युद्धे साह्यार्थम् त्रिदिवौकसाम् यत्र वैश्रवणो राजा जम्बूमुपनिषेवते यो राजा पर्वतेन्द्राणाम् बहुकिन्नरसेविनाम् विहारसुखदो नित्यम् भ्रातुस्ते राक्षसाधिपा। तत्रैष रमते श्रीमान् बलवान् वानरोत्तमः युद्धेष्वकर्थनो नित्यम् क्रथनो नाम यूथपः। वृतः कोटिसहस्रेण हरीणाम् समवस्थितः एषैवाशंसते लङ्काम् स्वेनानीकेन मर्दितुम्। यो गङ्गामनुपर्येति त्रासयन् गजयूथपान् हस्तिनाम् वानराणाम् च पूर्ववैरमनुस्मरन्। एष यूथपतिर्नेता गर्जन् गिरिगुहाशयः गजान् रोधयते वन्यानारुजंश्च महीरुहान्। हरीणाम् वाहिनी मुख्यो नदीम् हैमवतीमनु उशीरबीजमाश्रित्य मन्दरम् पर्वतोत्तमम्। रमते वानरश्रेष्ठो दिवि शक्र इव स्वयम् एनम् शतसहस्राणाम् सहस्रमभिवर्तते। वीर्यविक्रमदृप्तानाम् नर्दताम् बाहुशालिनाम् स एष नेता चैतेषाम् वानराणाम् महात्मनाम्। स एष दुर्धरो राजन् प्रमाथी नाम यूथपः। वातेनेवोद्धतम् मेघम् यमेनमनुपश्यसि
अनीकमपि संरब्धम् वानराणाम् तरस्विनाम् उद्धूतमरुणाभासम् पवनेन समन्ततः विवर्तमानम् बहुशो यत्रैतद्बहुलम् रजः एते सितमुखा घोरा गोलाङ्गूला महाबलाः शतम् शतसहस्राणि दृष्ट्वा वै सेतुबन्धनम् गोलाङ्गूलम् महाराज गवाक्षम् नाम यूथपम् परिवार्याभिनर्दन्ते लङ्काम् मर्दितुमोजसा भ्रमराचरिता यत्र सर्वकालफलद्रुमाः यम् सूर्यस्तुल्यवर्णाभमनुपर्येति पर्वतम् यस्य भासा सदा भान्ति तद्वर्णा मृगपक्षिणः यस्य प्रस्थम् महात्मानो न त्यजन्ति महर्षयः सर्वकामफला वृक्षाः सदा फलसमन्विताः मधूनि च महार्हाणि यस्मिन् पर्वतसत्तमे तत्रैष रमते राजन् रम्ये काञ्चन पर्वते मुख्यो वानरमुख्यानाम् केसरी नाम यूथपः षष्टिर्गिरिसहस्राणि रम्याः काञ्चन पर्वताः तेषाम् मध्ये गिरिवरस्त्वमिवानघरक्षसाम् तत्रैके कपिलाः श्वेतास्ताम्राः स्यामधुपिङ्गलाः निवसन्त्यन्तिमगिरौ तीक्ष्णदंष्ट्रानखायुधाः सिंहा इव चतुर्दंष्ट्रा व्याघ्रा इव दुरासदाः सर्वे वैश्वानरसमाज्वलदाशीविशोपमाः सुदीर्घाञ्चितलाङ्गूला मत्तमातङ्गसन्निभाः महापर्वतसङ्काशा महाजीमूतनिस्वनाः वृत्तपिङ्गलनेत्रा हि महाभीमगतिस्वनाः मर्दयन्तीव ते सर्वे तस्थुर्लङ्काम् समीक्ष्यते एष चैषामधिपतिर्मध्ये तिष्ठति वीर्यवान् जयार्थी नित्यमादित्यमुपतिष्ठति वीर्यवान् नाम्ना पृथिव्याम् विख्यातो राजन् शतबलीति यः एषैवाशंसते लङ्काम् स्वेनानीकेन मर्दितुम् विक्रान्तो बलवान् शूरः पौरुषे स्वे व्यवस्थितः रामप्रियार्थम् प्राणानाम् दयान्न कुरुते हरिः गजो गवाक्षो गवयो नलो नीलश्च वानरः एकैकमेव योधानाम् कोटिभिर्दशभिर्वृतः तथान्ये वानरश्रेष्ठा विन्ध्यपर्वतवासिनः न शक्यन्ते बहुत्वात्तु सङ्ख्यातुम् लघुविक्रमाः सर्वे महाराज महाप्रभावाः सर्वे महाशैलनिकाशकायाः सर्वे समर्थाः पृथिवीम् क्षणेन कर्तुम् प्रविध्वस्तविकीर्णशैलाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 27 सर्गः।